वीरः हनूमान् कृष्णाञ्जनेययोः युद्धम्। द्वापरयुगे कृष्णः यदुवंशे जन्म प्राप्य लोककण्टकान् दुष्टान् कंसादीन् संहृत्य प्रजानां सुखदुःखं विचारयन् द्वारकानगरे अष्टराज्ञिभिः सह विराजते स्म। तस्मिन् समये कृष्णस्य अग्रजः बलरामः यादवानां प्रमुखत्वेन स्थित्वा राज्यपालनं कुर्वन् आसीत्। कृष्णः सत्यभामया सह गत्वा नरकासुरस्य संहारं कृतवान्। सत्यभामा अपि युद्धे कृष्णस्य साहाय्यं कृतवती। तस्मात् दिनात् आरभ्य सत्यभामा सगर्वं चिन्तयति स्म यत् कृष्णस्य अष्टराज्ञिषु अहम् एव श्रेष्ठा इति। नारदः कदाचित् देवलोकतः पारिजातपुष्पम् आनीय रुक्मिण्यै दत्तवान्। वस्तुतः कृष्णस्य पत्नी अहम् एव। एवं स्थिते अपूर्वं पारिजातपुष्पं सपत्न्यैः रुक्मिण्यैः दत्तं नारदेन इति ज्ञात्वा सत्यभामा नितरां कुपिता। सत्यभामायाः कोपं शमयितुम् इच्छन् कृष्णः गरुडवाहनेन तां देवलोकं नीत्वा पारिजातवृक्षम् एव उत्पाट्य गच्छन् आसीत्। तदा इन्द्रः स्वकीयं वज्रायुधं गरुडस्य उपरि क्षिप्तवान्। तदा गरुडः स्वपक्षाभ्यां वज्रायुधं निगृह्णन् तत्रैव स्थगितवान्। तदारभ्य गरुडः अहं बलवान् इति चिन्तयन् गर्वेण व्यवहरति स्म। सत्यभामा अपि पारिजातवृक्षं गृहस्य पुरतः उद्याने वर्धयन्ती आत्मानम् एव श्रेष्ठं मन्यमाना गर्वम् अनुभवति स्म। बलरामः महाबलान् अनेकान् दुष्टान् नरकासुरस्य प्राणमित्रं भयङ्करं पुच्छरहितं द्विवदनामकं नरवानरं स्वकीयेन हलायुधेन संहृतवान्। एतेन बलरामः अपि स्वकीयं पराक्रमम् एव श्रेष्ठं मन्यमानः गर्वितः जातः। सत्यभामायाः गरुडस्य बलरामस्य च गर्वः दिने दिने वर्धमानः एव आसीत्। एतत् ज्ञात्वा कृष्णः तान् विवेकं बोधयितुं समयं प्रतीक्षमाणः आसीत्। कदाचित् गरुडः सर्पशिशुं कञ्चित् गृहीतुम् उद्युक्तः। तावता तस्य सर्पशिशोः माता काञ्चनानामिकां सर्पिणी धावन्ती आगत्य शिशुम् उन्नीय नीतवती। गरुडः अपि ताम् अनुसृतवान्। रक्षन्तु रक्षन्तु इति प्रार्थयन्ती काञ्चना धावन्ती आसीत् मार्गे। तदा तस्याः आभिमुखं त्रिलोकसञ्चारी नारदः आगतवान्। सः काञ्चनाम् उक्तवान्, रामनाम जपन्ती हनुमन्तं शरणं गच्छतु। हनुमान् गन्धमादनपर्वते तपः आचरन् अस्ति। भवतीं रक्षितुं सः एव समर्थः। शीघ्रं गच्छतु इति। काञ्चना ततः गन्धमादनपर्वतं गत्वा शिशुं हनूमतः पादयोः पुरतः संस्थाप्य राम राम रक्षतु इति वदन्ती हनूमन्तं नमस्कृतवती। तदा हनूमान् नेत्रे उन्मील्य ताम् उक्तवान्, मम आश्रमे निर्भयेन तिष्ठतु इति। तावता गरुडः काञ्चनाम् अनुसरन् हनूमतः समीपम् आगतवान्। गरुडं दृष्ट्वा हनूमान् उक्तवान्, हे पक्षीन्द्र, भवतः बुभुक्षा अस्ति चेत् माम् एव खादतु इति। सर्पः एव मम आहारः न तु वानरः इति वदन् गरुडः काञ्चनां तस्याः शिशुं च ग्रहीतुम् उद्युक्तः। तदा हनूमान् स्वपुच्छेन गरुडस्य पक्षौ बद्ध्वा वेगेन तम् आकाशे क्षिप्तवान्। हनूमता क्षिप्तः गरुडः द्वारकानगरे बलरामस्य पुरतः पतितः।
काञ्चना हनुमन्तं नमस्कृत्य पुत्रेण सह नागलोके स्थितस्य अग्रजस्य वासुकेः समीपं गतवती। हनूमतः कारणतः गरुडस्य अपमाननं जातम् इति श्रुत्वा बलरामः गरुडम् उक्तवान्, गरुड, चिन्तां मा करोतु, अहं विचारयिष्यामि हनूमन्तम्। बलरामः आह्वयति इति गत्वा तं वदतु इति। गरुडः भयेन एव हनूमतः समीपं गत्वा उक्तवान्, बलरामः भवन्तम् आह्वयति इति। हनूमान् गरुडस्य वचनं न लक्षितवान् एव। तदा गरुडः स्वपक्षौ वेगेन कम्पयन् चञ्च्वा हनूमन्तं घातयितुम् उद्युक्तः। किन्तु किञ्चित् पूर्वं जातं स्वपराभवं स्मृत्वा गरुडः भीतः। हनूमान् कोपेन पुनरपि माम् उन्नीय आकाशे क्षिपति चेत् का गतिः मम? अतः अत्र स्थित्वा वृथा कालयापनापेक्षया गत्वा विषयं बलरामम् एव निवेदयिष्यामि इति चिन्तयन् गरुडः ततः प्रतिगतवान्। अनन्तरं गरुडः बलरामसमीपं गत्वा प्रवृत्तं सर्वं निवेदितवान्। तस्मिन् समये कृष्णः बलरामसमीपे किमपि सम्भाषणं कर्तुं तत्र आगतः आसीत्। सः गरुडेन उक्तं श्रुत्वा, गच्छतु, रामः एव भवन्तम् आह्वयन् अस्ति इति हनूमन्तं वदतु इत्युक्त्वा गरुडं प्रेषितवान्। गरुडः पुनरपि हनूमतः समीपं गत्वा, रामः आह्वयति भवन्तं, शीघ्रम् आगच्छतु इत्युक्तवान्। एतत् श्रुत्वा हनूमान् अनुक्षणं गरुडेन सह द्वारकां गत्वा राम राम इति आहूतवान्। तदा बलरामः सगर्वम् उत्थाय हनूमतः समीपं गत्वा, अहं न रामः अपि तु बलरामः, बलरामाय नमः इति त्रिवारं भवान् वदति चेत् एव अहं भवन्तं क्षन्तुं शक्नुयाम् इति उक्तवान्। एतत् श्रुत्वा अतीव कुपितः हनूमान्, किं भवान् बलरामः वा अबलरामः वा इति दन्तप्रदर्शनं कुर्वन् उपहासपूर्वकं पृष्टवान्। हनूमतः वचनेन अपमानितः बलरामः स्वकीयं हलायुधं हनूमतः उपरि पातयितुम् उद्युक्तः। तदा हनूमान् स्वपुच्छेन तत् आयुधं पुटीकृत्य क्षिप्तवान्। बलरामः पुनः हनूमन्तं ताडयितुं समीपम् आगतवान्। तदा हनूमान् बलरामस्य हस्तौ दृढं गृहीत्वा उन्नीतवान्। एतत् सोढुम् अशक्तः बलरामः मूर्छितः तत्रैव पतितः च। बलरामः मूर्छावस्थायां पूर्वतनवृत्तान्तं स्मृतवान्। रामस्य पट्टाभिषेकः यदा समाप्तः तदा लक्ष्मणः उच्चैः हसितवान्। सभायाम् उपविष्टाः सर्वे अपि लक्ष्मणः अस्मान् एव उपहसितवान् इति विचिन्त्य अवमानताः जाताः। एतत् ज्ञात्वा रामः लक्ष्मणं ताडयितुम् उद्युक्तः। तदा हनूमान् अग्रे आगत्य रामं निवारितवान्। अनन्तरं हनूमान् लक्ष्मणं पृष्ट्वा हासस्य कारणं ज्ञात्वा सभासदः उक्तवान्, वनवाससमये सीतारामयोः रक्षणं कुर्वन् लक्ष्मणः 14 वर्षाणि यावत् निद्राहारादिकं परित्यज्य निद्रां सूचितवान् आसीत् यत् रामस्य पट्टाभिषेकानन्तरम् आगच्छतु इति। लक्ष्मणस्य परतया तस्य पत्नी ऊर्मिला एव निद्रां करोति स्म। 14 वर्षाणि निद्राहारादिकं विना कठोरम् उपवासं यः कृतवान् तेन एव इन्द्रजितः मरणम् इति विधिलिखितम् आसीत्। तस्मात् रामस्य पट्टाभिषेकानन्तरं क्षणमपि विलम्बम् अकुर्वती निद्रा अनुक्षणम् आगता। तदर्थं लक्ष्मणः उच्चैः हसितवान् इति। हनूमतः एतत् वचनं श्रुत्वा रामः लक्ष्मणं, वनवाससमये अहं कदाचित् खादितुं भवते एकं कदलीफलं दत्तवान् आसम्। तत् किं कृतवान्?
न खादितवान् वा भवान् इति पृष्टवान्। तदा लक्ष्मणः लवित्रेण स्वकीयम् उरुं कर्तयित्वा तत्र विद्यमानं कदलीफलं निष्कास्य अग्रजेन प्रीत्या दत्तं कदलीफलं रामप्रसादः इति कारणतः शरीरे गोपितवान् आसम्। इदानीं मम उपवासव्रतं समापयन् अस्मि इति वदन् तत् फलं खादितवान्। एतद् दृष्ट्वा रामः लक्ष्मणम् आलिङ्ग्य, वत्स, आगामि जन्मनि अहं भवतः अनुजः भूत्वा ऋणमुक्तः भविष्यामि इति उक्तवान्। बलरामः मूर्छावस्थायां ज्ञातवान् यत् अहम् एव लक्ष्मणः इति। सः मूर्छातः उत्थाय हनूमन्तं सञ्जीव, पूर्वं भवान् सञ्जीविनीम् आनीय माम् उज्जीवितवान् आसीत्। इदानीं मूर्छावस्थायाम् एव अहं विवेकं यथा प्राप्नुयाम् तथा कृतवान्। आगच्छतु, रामं पश्याव इति वदन् तं कृष्णसमीपं नीतवान्। कृष्णः हनूमन्तं दृष्ट्वा मुष्टिं प्रदर्शयन् मम अग्रजं बलरामम् एव तिरस्करोति वा भवान्? कियत् धैर्यं भवतः इति वदन् तं मुष्टियुद्धार्थम् आहूतवान्। अनन्तरं तयोः युद्धम् आरब्धम्। कृष्णाञ्जनेययोः युद्धं बहुकालं यावत् प्राचलत्। आत्मना सह युद्धं कुर्वन्तं कृष्णम् आत्मनि एव प्रशंसन् हनुमान् बलेन मुष्टिप्रहारं कृतवान्। तेन कृष्णः अधः पतितवान्। आयासेन विजयोत्साहेन च रममाणस्य हनूमतः उपरि कृष्णः झटिति आक्रमणं कृत्वा उरसि बलेन मुष्टिप्रहारं कृतवान्। तस्मिन् समये हनूमतः शरीरे कृष्णस्य पादस्पर्शः जातः। कृष्णस्य पादस्पर्शेन हनूमान् ज्ञातवान् यत् रामः एव कृष्णरूपेण अवतारं कृतवान् इति। पूर्वं लङ्कायां रामः सीतां कठोरम् उक्तवान् आसीत् अग्निप्रवेशं करोतु इति। तदा सीता दुःखेन अश्रूणि स्रावयन्ती आसीत्। तां घटनां स्मरन् कुपितः हनूमान् मुष्टिं प्रदर्शयन् उक्तवान्, राम, मया सह युद्धं करोतु इति। तदा रामः मन्दहासपूर्वकम् उक्तवान्, हनूमान्, इदानीं भवता सह युद्धं कर्तुम् अशक्तः अहम्। अग्रिमकाले कदाचित् भवता सह युद्धं कृत्वा भवतः आशां पूरयिष्यामि इति। हनूमान् तं सन्दर्भम् ऊहितवान्। सः रामं नमस्कुर्वन्, राम, भवान् रामरूपेण एव प्रदर्श्य कृपया माम् अनुगृह्णातु इति भक्त्या प्रार्थितवान्। तदा रामः, क्षणं तिष्ठतु, लक्ष्मणः अत्रैव अस्ति, सीता अपि आगच्छतु इत्युक्त्वा सत्यभामाम् आह्वातुं कञ्चित् प्रेषितवान्। सत्यभामा प्रतिजन्म अपि अहम् एव कृष्णस्य पत्नी इति सगर्वं चिन्तयन्ती आसीत्। सा कृष्णस्य आह्वानं श्रुत्वा ततोपि गर्विता। सीता यथा अलङ्कारं करोति तथा आत्मानम् अलङ्कृत्य आगमिष्यामि, अतः किञ्चित् विलम्बः भवति इति वदतु कृष्णम् इत्युक्त्वा प्रेषितवती। अनन्तरम् आत्मानम् अलङ्कर्तुम् आरब्धवती। अशोकवने सीता यथा निरालङ्कारा आसीत् तादृशं वेषं न सर्वथा इष्टवती सत्यभामा। सा पट्टाभिषेककार्यक्रमानुगुणम् अलङ्कृतवती। बहूनि आभरणानि धृत्वा, कौशेयशाटिकां धृत्वा, शिरसि पारिजातपुष्पं धृत्वा, इदानीम् अहं साक्षात् सीता इव सुन्दरी अस्मि इति सगर्वं चिन्तयन्ती आगत्य कृष्णस्य पार्श्वे स्थितवती। हनूमान् सत्यभामां दृष्ट्वा उक्तवान्, मातः, भवती चन्द्रसेना खलु? कृष्णावतारसमये रामः उक्तवान् आसीत् यत् चन्द्रसेनाम् अपि अष्टराज्ञीषु अन्यतमात्वेन स्वीकरिष्यामि इति। तत् वचनं पालितवान् अस्ति रामः। वस्तुतः भवती धन्या इति। एतेन वचनेन सत्यभामा पूर्ववृत्तान्तं स्मृतवती।
तदा सा गर्वं परित्यज्य रुक्मिण्याः समीपं गत्वा भगिनी, रामस्य प्रियपत्नी सीता भवती आगत्य हनूमन्तम् अनुगृह्णातु इति सविनयं प्रार्थितवती। रुक्मिणी सीतारूपेण आगतवती। कृष्णः कोदण्डरामरूपेण हनूमन्तम् आशिषा अनुगृहीतवान्। बलरामः लक्ष्मणरूपेण रामस्य पार्श्वे सविनयं स्थितवान्। हनूमान् रामस्य पादौ एव पश्यन् भक्त्या नमस्कुर्वन् ब्रह्मानन्दे लीनः जातः। रामावतारम् उपसंहृत्य कृष्णः हनूमन्तं जागरयन् उक्तवान्, हनूमन्, भवान् गत्वा हिमालयसमीपस्थे कदलीवने तिष्ठतु। तत्र भवतः अनुजः वायुकुमारः भीमः आगमिष्यति। गदायुद्धस्य मल्लयुद्धस्य च सूक्ष्मान् विषयान् तं बोधयतु भवान् इति। सत्यभामा हनूमतः समीपम् आगत्य, मम रामस्य च मेलनं कारयित्वा भवान् मम सौभाग्यस्य कारणीभूतः जातः, अतः अहं कृतज्ञास्मि इति वदन्ती तं नमस्कृतवती। हनूमान् अपि सत्यभामां नमस्कुर्वन् उक्तवान्, भवती नाम्ना सत्यभामा, देवः सदा अपि सत्यम् एव शरणं गच्छति इति वचनं स्पष्टीकुर्वन् कृष्णः भवतीं परिणीय भवत्याः आशा पूरितवान्। सत्यपतिः इति नाम अपि प्राप्तवान्। वस्तुतः भवती भाग्यशाली, भवती सीतासमाना इति। हनूमतः वचनेन नितरां सन्तुष्टा सत्यभामा अद्य अहं भवतः सकाशात् सत्यं ज्ञातवती, गर्वं च त्यक्तवती इति उक्तवती। हनूमान् रुक्मिणीं कृष्णं च नमस्कृत्य गन्तुम् उद्युक्तः। तदा बलरामः हनूमन्तं प्रीत्या आलिङ्ग्य, सञ्जीविन्, भवतः कारणात् आत्मानं ज्ञातवान् अहम्। अहङ्कारं परित्यजामि, धन्यवादाः इति उक्तवान्। गरुडः हनूमन्तं नमस्कृत्य, वीरहनूमन्, क्षीरसागरे महाविष्णोः सन्निधाने मया सह भवान् अपि तिष्ठति इति महाविष्णुना उक्तम् आसीत्, तत् इदानीं स्मरामि अहम् इति वदन् हनूमता सह कदलीवनपर्यन्तम् अपि गतवान्। कदलीवनम् उन्नतैः कदलीवृक्षैः विविधैः फलवृक्षैः च पूर्णं सत् आह्लादकरम् आसीत्। हिमशिखरतः प्रवहन्ती जलधारा रजतम् इव भासते स्म। हनूमान् कदलीवनं प्रविश्य वृद्धवानररूपेण कस्यचित् कदलीवृक्षस्य मूलम् अवलम्ब्य उपविष्टवान्। तस्य पुच्छं वक्रतां विना मार्गस्य अवरोधपूर्वकं शयनम् अकरोत्। समीपे एव गदा अपि अस्ति। अनन्तरं हनूमान् नेत्रे निमील्य भक्त्या राममेव ध्यायन् रामनाम जपितुम् आरब्धवान्। अनुवर्तते।